श्रीगणेशाय नमः। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरिः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारिः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्या पतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। दद्याद्दयानुपवनो द्रविणाम्बुधारां अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवाय्यै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। दिगहस्तिभिः कनककुम्भमुखावसृष्टो स्वरवाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषो लोकाधिनाथगृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः। स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री जगद्धात्री स्तोत्रम्। आधारभूते चाधेये धृतिरूपे धुरन्धरे ध्रुवे ध्रुवपदे धीरे जगद्धात्री नमोऽस्तु ते। शवाकारे शक्तिरूपे शक्तिस्थे शक्तिविग्रहे शाक्ताचारप्रिये देवी जगद्धात्री नमोऽस्तु ते। जयदे जगदानन्दे जगदेकप्रपूजिते जय सर्वगते दुर्गे जगद्धात्री नमोऽस्तु ते। सूक्ष्मातिसूक्ष्मरूपे च प्राणापानादिरूपिणी भावाभावस्वरूपे च जगद्धात्री नमोऽस्तु ते। कालादिरूपे कालेशे कालाकालविभेदिनी सर्वस्वरूपे सर्वज्ञे जगद्धात्री नमोऽस्तु ते। महाविघ्ने महोत्साहे महामाये वरप्रदे प्रपञ्चसारे साध्वीशे जगद्धात्री नमोऽस्तु ते। अगम्ये जगतामाद्ये माहेश्वरि वराङ्गने अशेषरूपे रूपस्थे जगद्धात्री नमोऽस्तु ते। द्विसप्तकोटिमन्त्राणां शक्तिरूपे सनातनी सर्वशक्तिस्वरूपे च जगद्धात्री नमोऽस्तु ते। तीर्थयज्ञतपोदान योगसारे जगन्मयी त्वमेव सर्वं सर्वस्थे जगद्धात्री नमोऽस्तु ते। दयारूपे दयादृष्टे दयार्द्रे दुःखमोचनी सर्वापत्तारिके दुर्गे जगद्धात्री नमोऽस्तु ते। अगम्यधाम धामस्थे महायोगी सहृत्पुरे अमेयभावकूटस्थे जगद्धात्री नमोऽस्तु ते। अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीरजुषतां कांसोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियां। मनसः काममाकूतिं वाचः सत्यमशीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममयि मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभासिनि वेदनुते। पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते। जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते। मंगलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवी भार्गवी मंत्रस्वरूपिणि मंत्रमयी सुरगणपूजित शीघ्रफलप्रद ज्ञान विकासिनि शास्त्रनुते। भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमयि रथ गज तुरग पदादि समावृत परिजन मंडित लोकनुते। हरिहर ब्रह्म सुपूजित सेवित ताप निवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमयि गुणगणवारिधि लोकहितैषिणि स्वर सप्तभूषित गाननुते। सकल सुरासुर देव मुनीश्वर मानव वंदित पादयुते जय जय हे मधुसूदन कामिनि संतान लक्ष्मी त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञान विकासिनि गानमयि अनुदिन मर्चित कुंकुम धूसर भूषित वासित वाद्यनुते। कनक धरा स्तुति वैभव वंदित शंकर देशिक मान्य पदे जय जय हे मधुसूदन कामिनि विजय लक्ष्मी सदा पालय माम्। प्रणत सुरेश्वरी भारती भार्गवी शोक विनाशिनि रत्नमयि मणिमय भूषित कर्ण विभूषण शांति समावृत हास्य मुखे। नवनिधि दायिनि कलिमलहारिणि कामित फलप्रद हस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिन धिमि धिन धिमि धिन धिमि दुन्दुभिनाद सुपूर्णमय घुम घुम घुं घुम घुं घुम घुं घुम शंख निनाद सुवाद्यनुते। वेद पुराण इतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते जय जय हे मधुसूदन कामिनि धन लक्ष्मी रूपेण पालय माम्। अथ श्री दामोदराष्टकम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। ऊलूखलेन संबद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। ऊलूखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः। नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं। तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं। भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। श्री जगद्धात्री अष्टलक्ष्मी दामोदर देवार्पणमस्तु। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्या पतेत्तदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायाः। दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्म घर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। दिगहस्तिभिः कनककुम्भमुखावसृष्टो स्वरवाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषो लोकाधिनाथ गृहिणीममृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः। स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री जगद्धात्री स्तोत्रम्। आधारभूते चाधेये धृतिरूपे धुरन्धरे ध्रुवे ध्रुवपदे धीरे जगद्धात्री नमोऽस्तु ते। शवाकारे शक्तिरूपे शक्तिस्थे शक्तिविग्रहे शाक्ताचारप्रिये देवी जगद्धात्री नमोऽस्तु ते। जयदे जगदानन्दे जगदेकप्रपूजिते जय सर्वगते दुर्गे जगद्धात्री नमोऽस्तु ते। सूक्ष्मातिसूक्ष्मरूपे च प्राणापानादिरूपिणी भावाभावस्वरूपे च जगद्धात्री नमोऽस्तु ते। कालादिरूपे कालेशे कालाकालविभेदिनी सर्वस्वरूपे सर्वज्ञे जगद्धात्री नमोऽस्तु ते। महाविघ्ने महोत्साहे महामाये वरप्रदे प्रपञ्चसारे साध्वीशे जगद्धात्री नमोऽस्तु ते। अगम्ये जगतामाद्ये माहेश्वरि वराङ्गने अशेषरूपे रूपस्थे जगद्धात्री नमोऽस्तु ते। द्विसप्तकोटिमन्त्राणां शक्तिरूपे सनातनी सर्वशक्तिस्वरूपे च जगद्धात्रि नमोऽस्तु ते। तीर्थयज्ञतपोदान योगसारे जगन्मयि त्वमेव सर्वं सर्वस्थे जगद्धात्रि नमोऽस्तु ते। दयारूपे दयादृष्टे दयार्द्रे दुःखमोचनी सर्वापत्तारिके दुर्गे जगद्धात्रि नमोऽस्तु ते। अगम्यधाम धामस्थे महायोगी सहृत्पुरे अमेयभावकूटस्थे जगद्धात्रि नमोऽस्तु ते। अथ श्रीसूक्ता। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहये श्रीर्मा देवीरजुषतां कांशोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपाशामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहये श्रियां। मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि संभव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हेममयि मुनिगणमण्डितमोक्षप्रदायिनि मञ्जुलभासिनि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मि रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसर भूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे नवनिधिदायिनि कलिमलहारिणि कामितफलप्रदहस्तयुते जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिन् धिमि धिन् धिमि धिन् धिमि दुन्दुभिनाद सुपूर्णमये घुम घुम घुं घुम घुं घुम घुं घुम शङ्खनिनाद सुवाद्यनुते वेदपुराणेतिहास सुपूजित वैदिकमार्गप्रदर्शयुते जय जय हे मधुसूदन कामिनि धनलक्ष्मि रूपेण पालय माम्। अथ श्री दामोदराष्टकम्। दामोदराय कृष्णाय। करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलूखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलूखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। श्री जगद्धात्री अष्टलक्ष्मी दामोदर देवार्पणमस्तु। अथ श्री कनकधारा स्तोत्रम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविदविशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। बाहुवन्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मय्यापतेत्तदिह मन्थरमीक्षणार्धं। मन्दालसं च मकरालयकन्यकायाः दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारि हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। दिगहस्तिभिः कनककुम्भमुखावसृष्टो स्वरवाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषो लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयायाः। स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। अथ श्री जगद्धात्री स्तोत्रम्। आधारभूते चाधेये धृतिरूपे धुरन्धरे ध्रुवे ध्रुवपदे धीरे जगद्धात्री नमोऽस्तु ते। शवाकारे शक्तिरूपे शक्तिस्थे शक्तिविग्रहे शाक्ताचारप्रिये देवी जगद्धात्री नमोऽस्तु ते। जयदे जगदानन्दे जगदेकप्रपूजिते जय सर्वगते दुर्गे जगद्धात्री नमोऽस्तु ते। सूक्ष्मातिसूक्ष्मरूपे च प्राणापानादिरूपिणी भावाभावस्वरूपे च। जगद्धात्री नमोऽस्तु ते। कालादिरूपे कालेशे कालाकालविभेदिनी सर्वस्वरूपे सर्वज्ञे जगद्धात्री नमोऽस्तु ते। महाविघ्ने महोत्साहे महामाये वरप्रदे प्रपञ्चसारे साध्वीशे जगद्धात्री नमोऽस्तु ते। अगम्ये जगतामाद्ये माहेश्वरि वराङ्गने अशेषरूपे रूपस्थे जगद्धात्री नमोऽस्तु ते। द्विसप्तकोटिमन्त्राणां शक्तिरूपे सनातनी सर्वशक्तिस्वरूपे च जगद्धात्री नमोऽस्तु ते। तीर्थयज्ञतपोदान योगसारे जगन्मयि त्वमेव सर्वं सर्वस्थे जगद्धात्री नमोऽस्तु ते। दयारूपे दयादृष्टे दयार्द्रे दुःखमोचनी सर्वापत्तारिके दुर्गे जगद्धात्री नमोऽस्तु ते। अगम्यधाम धामस्थे महायोगी सहृत्पुरे अमेयभावकूटस्थे जगद्धात्री नमोऽस्तु ते। अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहये श्रीर्मा देवीरजुषतां कांशोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपाशामलां ज्येष्ठा मलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहये श्रियां। मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि संभव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मा आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मा आवह। तां मा आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहं। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। अथ श्री अष्टलक्ष्मी स्तोत्रम्। सुमनसवन्दित सुन्दरि माधवि चन्द्रसहोदरि हेममयि मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलभासिनि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षिणि शान्तियुते जय जय हे मधुसूदन कामिनि आदिलक्ष्मि सदा पालय माम्। अहि कलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदा पालय माम्। जय वरवर्णिनि वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रद ज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रद शास्त्रमये रथगजतुरगपदादिसमावृत परिजनमण्डितलोकनुते हरिहर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदन कामिनि गजलक्ष्मी रूपेण पालय माम्। अहि खगवाहिनि मोहिनि चक्रिणि रागविवर्धिनि ज्ञानमये गुणगणवारिधि लोकहितैषिणि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुते जय जय हे मधुसूदन कामिनि सन्तानलक्ष्मि त्वं पालय माम्। जय कमलासनि सद्गतिदायिनि ज्ञानविकासिनि गानमये अनुदिनमर्चितकुङ्कुमधूसर भूषितवासितवाद्यनुते कनकधरास्तुतिवैभववन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदन कामिनि विजयलक्ष्मि सदा पालय माम्। प्रणतसुरेश्वरि भारति भार्गवि शोकविनाशिनि रत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृतहास्यमुखे। नवनिधि दायिनि कलिमलहारिणि कामित फल प्रद हस्तयुते। जय जय हे मधुसूदन कामिनि विद्यालक्ष्मि सदा पालय माम्। धिमि धिमि धिन धिमि धिन धिमि धिन धिमि दुन्दुभिनाद सुपूर्णमय। घुम घुम घुं घुम घुं घुम घुं घुम शंख निनाद सुवाद्यनुते। वेद पुराण इतिहास सुपूजित वैदिक मार्ग प्रदर्शयुते। जय जय हे मधुसूदन कामिनि धन लक्ष्मी रूपेण पालय माम्। अथ श्री दामोदराष्टकम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलूखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलूखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। श्री जगद्धात्री अष्टलक्ष्मी दामोदर देवार्पणमस्तु।